i माजश्च मे प्रभवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीरिश्च मे कृतश्च मे श्वरश्च मे श्लोकश्च मे श्रावश्च मे सूर्यश्च मे ज्योतिश्च मे दुहश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे षष्ठ मे चित्तञ्च मधीतं च मे वाच मे वनश्च मे चक्षश्च मे श्रोत्रं च मे रक्षश्च मे बलं च मोजश्च मे दघश्च मयश्च मे जराजम आत्मा च मे धनुश्च मे शर्वज मे वर्मज मे

श्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे भोक्तञ्च मे सुकृतम् च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुमधञ्च मरुद्धञ्च मरुद्धिश्च मे क्लपतञ्च मे ग्लप्तिश्च मे मतिश्च मे सुमतिश्च मे

धूमाश्च मे मथुराश्च मे ब्रियङ्गवश्च मेण वश्च मे शमगाश्च मे निवाराश्च मे

श्च मे गतिश्च मे अग्निश्च मंद्रश्च मे सोमश्च महींद्रश् मेत भीज मेन्द्रश मे सरस्वतीन्हींद्रश्च मे बृहस्पतिश्च महींद्रश्च मे मित्रेज महिंद्रश मे धाज महींद्रस्णुश महेन्द्रश्च मे विनौज महींद्रश्च मे मरद महींद्रस् विश्व मे देश मे पृथ्विवीज महींद्रश्च मे नरेक्श महींद्रश मे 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 न्द्रश्च मे प्रजापदेश्च महि अगं शुश्च मे रश्मिश्च मेदाभ्यश्च मेधिपतिश्च मोपालं शुश्च मेन्दर्यमश्च मैन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रदे मे शुक्रश्च मे मन्थीरम आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मनुग्रहाश्च मे दिग्रात्याश्च मे वैष्णे